श्रीगुरुभ्यो नमः। हरि ओम। गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ओम गणानां त्वा गणपतिज्ञो हवामहे प्रियाणां त्वा प्रियपतिज्ञो हवामहे निधीनां त्वा निधिपतिज्ञो हवामहे वसो मम प्रणो यच्छत्वर्यमा प्रपूषा प्रसरस्वती प्रवाग्देवी दादातु नः हर्यमणं बृहस्पतिमिन्द्रं दानाय चोदय वाचं विष्णज्ञो सरस्वतीज्ञो सवितारं च वाजिनं पावकानः सरस्वती वाजेभिर्वाजिनीवती यज्ञं वष्टुधिया वासुः। ओम गायत्री तृष्टुब्जगत्यनुष्टुप् पंक्त्या सह बृहत्युष्णिः गगुप्सूचिभिः संयन्तु त्वा द्विपदायाश्चतुष्पदास्त्रिपदायाश्च षट्पादाः विच्छन्दायाश्च सच्छन्दाः सूचिभिः संयन्तु त्वा महानाम्न्यो रेवत्यो विश्वाजा प्रभुवारीः मैघीर्विद्युतो वाजः सूचिभिः संयन्तु त्वा नार्यस्ते पत्न्यो लोमविचिन्वन्तो मनीषया देवानां पत्न्यो दिशः सूचिभिः संयन्तु त्वा रजता हरिणीस्ये सायुजो युज्यन्ते कर्माभिः अश्वस्य वाजिनस्त्वचिषिमाः संयन्तु संयन्ति कुविदङ्गयवामन्तो यवं तिथ्यथा दान्त्यानुपूर्वं वियूय एहे हैशां कृणु हि भोजानानि ये बर्हिषो नमा उक्तिर्न जग्मुः कस्त्वाच्यादि कस्त्वा विशास्ति कस्ते गात्राणि संयति क ऊते शमिता कविः अर्तवस्त अर्धदा पर्वाशमितारो विशासतु संवत्सरस्य तेजासा शमेभिः संयन्तु त्वा अर्धमासाः परो ओग्मुषिते मासा आच्छ्यन्तु संयन्तः अहोरात्राणि मरुतो विलिष्टज्ञो सोदयन्तु ते दैव्या अध्वर्यवस्त्वाच्छ्यन्तु विचासासतु गात्राणि पर्वजस्ते सिमाः कृण्वन्तु संयन्ति द्यौस्ते पृथिव्यन्तरिक्षं वायुश्छिद्रं प्रोणातु ते सूर्यस्ते नक्षत्रैः सह लोकं क्रोणोतु साधुया शन्ते परेभ्यो गात्रेभ्यः समस्तवारेभ्यः समस्तभ्यो मज्यभ्यः वस्तु तन्वैतवा कस्विदेकाकी चारितिक उस्विज्जायते पुनः किग्गुस्विद्धिमस्याभेषजं किं वावपानं महत् सूर्या एकाकी चारिति चन्द्रमा जायते पुनः अग्निर्हिमस्याभेषजं भूमिरावपानं महत् किग्गुस्वित्सूर्या समञ्जोधिः किग्गुंसा मुद्रसामग्गुंसराः किग्गुस्वित्पृथिव्ये वर्षी यः कस्या मात्रा न विद्यते ब्रह्मसूर्या समञ्जोतिर्जौः सा मुद्रसा मग्गुंसराः इन्द्रः पृथिव्ये वर्षी यान्गोस्तु मात्रा न विद्यते पृच्छामि त्वा जतये देवसखयदि त्वमत्र मनासा जगन्धा येषु विष्णुस्त्रिषु पदेष्वेष्टस्तेज विश्वम्भुवान् मा विवेशा अपि तेषु त्रिषु पदेष्वस्मि येषु विश्वम्भुवान् मा विवेश सद्यः पर्येमि पृथिवीमुदद्यामेकेनाङ्गेन दिवो अस्य पृष्ठं केष्वन्तः पुरुष आविवेश कान्यन्तः पुरुषे अर्पितानि एतद्ब्रह्मन्नुपावल्हामसि त्वागिग्गुस्सन्न प्रतिवोचास्यत्र पञ्चस्वन्तः पुरुष आविवेशतान्यन्तः पुरुषे अर्पितानि एतत्त्वात्र प्रतिमन्वानो अस्मिन् मायया भवस्युत्तारो मतु कास्वीदासीत् पूर्वचित्तिः किग्गुस्वीदासीत् बृहद्वयाः कास्वीदासीत् पिलिप्पिला कास्वीदासीत् पिशङ्गिला द्यौरा आसीत् पूर्वचित्तिरश्वा आसीत् बृहद्वयाः अवीरासीत् पिलिप्पिला रात्रिरासीत् पिशङ्गिला का ई मरे पिशङ्गिला का ईं कुरु पिशङ्गिला क ई मास्कन्दा मर्षति क ईं पन्थां विसर्पति अजारे पिशङ्गिला स्वावित्कूरु पिशङ्गिला शश आस्कन्दा मर्षत्य हि पन्थां विसर्पति कत्यस्य विष्टाः कत्यक्षराणि कति होमास कतिधा समिद्धः
यज्ञस्य त्वा विदथा पृच्छमत्र कतिहोर्तार ऋतुषो याजन्ति शालस्य विष्ठाश्शतमक्षराण्यशीतिर्होमा समिधो हदिस्रः यज्ञस्याते विदधा प्रब्रावीमि सप्तहोतार अर्धशो याजन्ति को अस्य वेदभुवानस्य नाभिङ्कोऽद्या वा पृथिवी अन्तरिक्षं कस्सूर्यस्य वेद बृहतो जनित्रं को वेद चन्द्रमा संयतोजाः वेदाहमस्य भुवानस्य नाभिं वेदद्या वा पृथिवी अन्तरिक्षं वेदसूर्यस्य बृहतो जनित्रमधो वेदचन्द्रमा संयतोजाः पृच्छामि त्वा परमन्दं पृथिव्याः पृच्छामि यत्र भुवानस्य नाभिः पृच्छामि त्वा वृष्णो अश्वस्य रेतः पृच्छामि वाजः पारमं व्योमा इयं वेदिः परो अन्तःपृथिव्या अयं यज्ञो भुवानस्य नाभिः अयज्ञो सोमो वृष्णो अश्वस्य रेतो ब्रह्मायं वाजः पारमं व्योमा शुभो स्वायम्भोः प्राथमोऽन्तर्माहत्यर्नवे ददेह गर्भामृत्वयं यतो जातः प्रजापातिः होता आयच्छत् प्रजापातिज्ञो सोमस्य महिम्नः जुषतां पिबातु सोमज्ञोऽतर्यजा प्रजापतेन त्वदेतान्यन्यो विश्वारूपाणि परिदा बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयग्गुस्याम पतायोरयीनाम् ॐ पूर्णमदः ॐ स्वस्ति हरिः ॐ